कामिका वीक्षितं मनश्चक्रे योगमायामुपासता ततो राजः ककुवाकरे मुखं प्राच्याभिलिम्पन्ननुरेण संस्थिते सचर्षणीनामुद्गाचुचो मृजन् प्रियः प्रियाया इव दीर्घदर्शन दृष्ट्वा गुमोद्वन्द्वमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनं च तत्कोमलगोभिरञ्जितं जगोकलं वामदृशामनो निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगीतमानसा आजन्मुरण्यो नमलाक्षितोद्यमा स यात्र कान्तो जललोलकुण्डला दुरन्त्यो भीं तुहन्त्यो भीयो काचिदोहमित्वा समुत्सुका पयोदिष्यतसंज्ञावमनुत्वास्याभाये परिवेशयन्तः तदित्वा पायन्त्याजसोऽन्त्याः शुश्रूषन्त्याः पतीं काचिदस्नन्त्योपासभोजनं निर्बन्ध्याः भुञ्जन्तोऽन्यान् नद्याः काचलोचने त्यक्त्यस्तवस्त्राभरणाः काचिच्छ्रान्तिकं तावारिमाणाः पतिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दापरतात्मानो नन्वर्तन्त मोहिता अन्तर्गताः काचिद्गोप्यो न विनिर्गमाः कृष्णं तद्भावनायुक्ता तद्योर्मिलितलोचना दुस्सह प्रेत गृहोति पितावतुता स्वाहा ध्यानप्राप्ता तथा श्रेष्ठो निर्विद्या श्रीमङ्गला तमेव परमात्मानं जारबुद्ध्याभिसंगताः सर्वगुणमयं देहं सद्याक्षीणबन्धनाः राजोवाचो कृष्णं विदुः परं कान्तं मधुगुणवतया मुने गुणप्रवाहो परमः तासां बुद्ध्यां कथं श्रीशुकवाच उक्तं पुरस्तादिते तैत्यासिद्धिं यथागतः विसन्नपि ऋषिकेशं कुन्ताधोक्षजप्रियाः नाम्नश्रेयसार्थाय मुक्तिर्भगवतो नृपो अप्यस्यापमेयस्य नृपस्य आत्मनः कामं क्रोधं भयं स्नेहो मैक्यं सौहृदमेव च नित्यं हरो विदधते यान्ति तन्मयतां हिते तथैवं विस्मयः कार्यो भवता भवद्यदे योगेश्वरेश्वरे कृष्णे यदि तद्मुच्यते तादृष्ट्वान्तगमायाः भगवान् विनियोषितः अवदद्वदतां श्रेष्ठो वातः वैषयिकमोहयन् श्रीभगवानुवाच स्वागतं वो महाभागाः वीरगर्वाणिवः यस्यानामयं कच्चित् भूतागमनकारणं हिरण्येषाधोरूपा घोरसुतनिषेविता इति यान्विदं देहं त्रीभिः सुमध्यमाः मातरः पितरः पुत्रा भ्राताः पतिस्वाः पश्यन्तो मां बन्धुसाध्युतं दृष्टं मनं कुसुमितं नागेशरञ्जितं यमुनानयनीरे यद्धरुवल्लभशोभितं तदयात्माचरं गोष्ठं शुश्रूषध्वं प्रतिष्ठति रुन्यन्ति वत्सा बालास्तवतान् पाययदुह्यतो अथवा मदविस्नेहात् भवत्यो यन्ति तासयाः आगता विपन्नं वा प्रियन्ते मयि जन्तवः अर्थो शुश्रूषणं प्रीणां परो धर्मो यमायया तद्बन्धूनां च कल्याण्याः प्रजानां चातपोषणं दुःशीलो दुर्भगो वृद्धो जनो रोग्यधनोऽपि वा अतिक्रीर्णः कव्यो लोके सुमिरपातकी अस्वस्थमशस्यं च भरूगच्छं भयावहं योगस्थितं च सर्वत्र औपत्यं कुलस्त्रियाः श्रवणात् ध्यानान् मयि भावो नो कीर्तना तथा सन्निकर्षेण ततो ग्रहान् इति विप्रियमागण्यो गोप्यो गोविन्दभाषितं षण्णामग्नसङ्कल्पाः तत्सूर्यजन्त्योरुदुःखवराः स्मतूष्णे प्रेष्ठं प्रियेतर्ममो प्रतिभासमानं कृष्णं तदर्थिविनिवर्त्यते सर्वकामाः नेत्रे विविच्य रुदितो महते स्मृते सन्नं भगद्गद्गुरो भवतानुरक्ताः गोप्यो मयिमं विभोरति भवान् कथितुं न संसं सन्त्यज्य सर्वविषयान् तव पादमूलं भक्ता भजस्व दुर्वग्रहमात्यजास्मात् देवो यथादिपुरुषो भजते मुमुक्षुं यत्पत्यपत्यसुहृदामनुवृत्तिरङ्गो
त्रीणां स्वधर्मेति धर्मपिताकयोक्तम् अष्टेन वेददुपदेश पदे तैषे रेचो भवान् धर्मृतां किल बन्धुरात्मा कुर्वन्ति हि तैरितं कुशलाः स्वात्मन् नित्यप्रिये पतिसुता धीरातितैः किम् अन्नः तुषीद परमेश्वरमांसचिन्त्या आशामृतां तैजराजरविन्दनेत्र चित्तं सुखेन भवता परतं गृहेषु यन्निविषत्तुतकराविकैः गत्ये पादौ पदं न चलस्तौ पादमूला यामा कथं व्रजमथो करवामि कृपा सिञ्चाङ्गनं पुष्पदत्तरामितपूरकेण आशावलोकगणवीगजरक्षयाग्निं नो चेन्मयं विरहितात्मतियुक्तदेहा ज्ञानेन यामपदयोः पदिसखेते यद्यपूजार्चितो पादमलं रमाया तत्तत्क्षणं कुचिदरण्यजनप्रियस्य अस्त्रात्मतत्त्वविधिनान्यसमक्षमङ्गो आतं तयाभिर्विता पदयापारयामा श्रीयत्पदाम्बुजविदच्चकिमे तुलस्या लब्ध्वा विवक्षति पदं किल वृत्तिदुष्टं यस्याः सतीक्षकृतेन सुरप्रियाः ततो वयं च तव पादरजापन्ना अन्ना प्रसीद विजिना धनतेऽग्निमूलं प्राप्ता विसृज्य वसति त्वदुपासनाः स्वन्दरस्मितनिरीक्षणतीव्रकामो तप्तात्मजमुखं तव कुण्डलस्य गण्डस्थलाधरसुरं हसितावलोकम् दत्ताभयं च भुजतन्नयुगं विलोक्य वक्षाश्रियैकरणं च भवामदास्या काव्यकृते कल्पना यत्पूक्षितेन सम्मोहितानि चरितानि चरेति लोक्याम् त्रैलोक्यसोमगमिदं चरीक्षरूपम् यज्ञोतिजर्जुमगाः परकान्यबिभ्रन् व्यक्तं भवान् मधुमयाति हरो विजातो एको यथादिपुरुषः स्वलोकगुप्ता तन्नो निजे करपङ्गयमार्तबन्धो तत्तस्तनेषु निसलक्षितगिरिणा श्रीशुवाच इति विप्लवितं तासां सुत्वा योगेश्वरेश्वरः सहस्रसदयं गोपीरात्मा रामोपरीर्वत् ताभिसुवेताभिर्धारतीटिनः क्षणोत्फुल्लमुखीभिरच्युतः उदारः सद्विजकुन्दतीजिते विरोचितैनाङ्गे गोडुभिर्वृतः उपगीयमाने उद्गायन् मणिदासदेवद्वः मालां विप्रजभेजयन्तीं यचरिन्मन्यैर्वनं नद्याः पूर्णमाविश्य गोपीभिर्हिमबालुकं रेमे तत्तरलानन्दो कुमुदामोदवायुना बाहुप्रसादरिरम्भकरारुकोलो एवं भगवता कृष्णान् लभ्यमाना महात्मना आत्मानं वेदिना मानिं योगिकं भुवि तासां तत्सौभाग्यं दीक्षमानन्दकेशवा दशमाय प्रसादाय तत्रीमाङ्गलेयो ओम सुत्ते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडावर्णनं नाम एकोनत्रिंशः श्रीरासविहारी चरणार्पणमस्तु। वासुदेवाय हरे परमात्मने प्रणतनाथाय गोविन्दाय ओम नमो भगवते वासुदेवाय। अथ त्रिंशः श्रीशुवाच अन्तर्हिते भगवती सहसैव विराजनाः अतप्यन्तं चक्षाणाः कर्णैरुत्वं गत्यानुरागस्त्रीभिरपेक्षितैः मनोरमालाभिहारिभिर्वैः आक्षेप्यचित्ता दानमापते तास्ताभिचित्ता जगृहो तदात्मिका गते स्मृतप्रेक्षणवासनादिशो प्रियाप्रियस्या प्रतिरूढमूर्तया असावं नेत्यपरास्तदात्मिका निवेदिषु कृष्णविहारिभिर्भ्रमा गायन्त उच्चैरमुमेव संगता विचित्कुर्मात्मकमात्मनात्मनं पवच्छुराकाशवनन्तरं वै भूतेषु सन्तं पुरुषं
ओम दृष्टो वा कच्चिदस्वस्तो प्रक्षुष्णोधनो मनः चन्द्रसुखस्वर्गतो रत्वा प्रेमहासावलोकैः कच्चित् कुलमहासुरसो नागमं नागसम्पकः रामानुजो मामिनीनामितो धर्मस्मिता कच्चित् तुलसी कल्याणे गोविन्दचरणप्रिये सहत्वादिकुलैर्यप्रत्यष्टस्थितिर्युच्युता बालकृतदर्शि वाकस्मिन् मल्लिके प्रीतिं भजनयाताः करस्पर्शेन माधव सूतप्रियालपनसा सनकोविदारो जम्बर्कबिल्लोत्कुलाम्रकदम्बनीपा देवे पराभवकायनो मुकुला संसंकृष्णविलयितात्माम् किं ते कृतं चिन्तपो बदके समाङ्गे स्पर्शोत्सवो पुलकिताङ्गहृदये विभासि अप्यङ्गि सम्भवो क्रमविक्रमाद्वा आहो वराभूषा परिमण्डले अप्येन पद्मपदतः प्रियेण गात्रे तन्मन्त्रशास्त्रविधिमच्युतो वा कान्ताङ्गसङ्गकुजुकुङ्कुमरन्दिताय वृन्दस्सदा कुलपतेर्वादिगन्धा बाहुं विलासोपधाय हेयपद्मो रामानुजस्तुलसिकालिकुलैर्मदान्धे अन्यमानेव शरणाम् किं वा विनन्दति चरणं प्रणयावलोकैः पृच्छते मानता बाहुर्नभ्यास्पृष्टा बृहस्पतिः नूनं तत्करजस्पृष्टा बिभ्रद्कुलकान्योः इत्यनुमत्तवतो गोप्तः कृष्णान्वेषणकातरा ईरावतस्तास्तायमतिकृतदात्मिका कस्याचित् पूतनायान्त्याः कृष्णायान्तुवत्स्तनं तोकायित्वा रुदत्तिन्यापता हंसघटायते दैत्यायित्वा जहारान्यामेका कृष्णानुभावना भङ्ग्यामासकाभ्यन्धी कृष्णन्ति भोजनशुने कृष्णानायते द्वितीयोपायन्ति च काचन वत्सायति हन्ति चान्या तन्त्रिका दीपकायते आहुयद्गायद्भक्तकृष्णस्तमनुकुर्वते वेणुं कुरन्ति क्रीडन्ति मन्याः संसन्ति साध्यते कस्याञ्चित् चलद्याः परानः कृष्णोऽहं पश्यामि ललितामिति जन्मना मामभये च वादवर्षाभ्यां तत्राणमेकमया इत्युक्त्वैकेन हस्तेन इत्युक्तव्यतिदेवरम् आरुह्येका भागम्यो स्वस्याः परामता दुष्टाहे कशुजातोऽहं फलानां दण्डध तत्रैको वाचहे गोपादावान्यं पश्यतोर्वरम् चक्षुषाद्गदब्धं गोपदासे क्षेममञ्जसा बद्धान्यात्सदाकाचित् तन्मे चतुर्मुखले पीतासुदग्धायाश्रं भेदे भीतिविडम्बरम् एवं कृष्णं समाना वृन्दावनगतास्तुः यच्छक्षुणोद्देशे वदानि फलमात्मनः वदानि वित्तमेतानि नन्दसूनोर्महात्मनः रक्षन्ते गुलां भूलो वज्रानं श्रियवादिभिः तैस्तैस्तत्तद्वीर्मन्वच्छन्ति मन्वच्छन्त्यो कृतो बला सस्यानि चेतानि यातायानन्दसूनुना अंसन्दस्तप्रकोष्ठायाः करेणोः करिणायः अनया राधितो नूनं भगवान् हरिश्वरः यन्नो विहाय गोविन्दः प्रीतो यामनीयतः धन्याहो नियाल्यो गोविन्दां व्यक्तिरेन्द्रः यां ब्रह्मेशो रमा देवी गधुर्मूर्धगरुते तस्यामुनिनाथो होमं कुर्वन् विद्येपदानि एका पालित गोपीनां रहो मुक्तेच्युताधनं न लक्ष्यन्ते बलान्यत्रो तस्यानुमन्त्रणाकुरे किद्यस्वदातां मन्ये प्रेयसी प्रिया इमान्यधिगमग्नानि पदानि वहतो वधूं गोप्याः पश्यत् कृष्णस्य भाराक्रान्तस्य काम्या अत्रावतो पिता कान्ता पुष्पहेतुर्महामना अत्र प्रसूतामस्याः प्रियार्थे प्रेयसा कृता प्रमदाकर्णे एते पश्यता सकले पदे केशप्रसादनं तत्र कामिन्याः कामिनां कृतं तानि चूडयता कान्ता भविष्यमेव देवे तया तात्मतो आत्मानामोपखण्डिता कामिनां दर्शयन्ते तीनां चैत्रवात्मता इत्येवं दर्शयन्तिस्ताः तीरो गोप्यो विद्येता यान् गोपी प्रिय कृष्णो विहायान्याः त्रियोगते सा च मेनेतदात्मानं वरिष्ठं समेषिताम् एत्वा गोपी कामयाना मामसो भजते प्रिया ततो दत्त्वा भवोद्देशं दृप्ता केशवमब्रवीत् न पारेयं चैत्वं नैवां यत्र ते मनः एवमुक्ताभिरामः सन्धारयितामिते ततस्तान्वर्धये कृष्णः सागरोन्मुद्यत आनादरमणप्रीष्यो क्वासि क्वासि महामुनिः
तस्यापि करुणायामे सखे दर्शयस्यते अन्विच्छन्तो भगवतो मार्गं गोप्यो विदुरः यदसुप्रियं श्रीशो मोहितां दुःखितां सखे त्यागतमागम्यो मार्गप्राप्तिं च माधवान् अवमानं च गुणात्मनात् शिष्यं परमं ययुः सौरशमनं च ज्योत्स्नायां विभाद्यते तन्मनस्कान्तरालापाः तद्विदेशान्तरात्मिकाः तद्गुणानेवनायित्यो नात्मनागाराणि सम्भुः पुनः प्रेमागत्यो कालिन्याः संभावना संवेदागो कृष्णं तदागमनकाङ्क्षिताः। ओम सत्य श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासपूजायां कृष्णान्वेषणं नाम त्रिंशः श्रीराधाकृष्णचरित्रार्पणमस्तु। श्रयते इंदिरा शाश्वतत्रै दैत्यदेशतां दीक्षुतावका त्वयि शरदुदासे साधुजात सरसिजोदरा श्रीमुषा दुषा सुरतनाथ ते असुरदासिका वरणे गतो विष जला राक्षसा बरस मारुता वैद्युता विषमया मदा विश्वतो मया दृश्यते वयो न खलु गोपिका नन्दनो भवान् अखिल देहान्तरात्मने लिखन साथी तो वेशगोप्तये सख्यो देवा सातनां कुले दिदितामयम् विष्णुदूर्यते शरणे संसते त्वया कनसरोरोहं कान्तकामनं शिरसि देहिना श्रीकरग्रहं जनातिहं वीरयोषिकां निधनस्मया ध्वंसनस्मया वदसखे भवान् किं करिष्मनो जलरुहाननं चारुदर्शनो प्रणतदेहिना पापकर्षणं त्रिचयानुगं श्रीनिकेतनं फणिफलार्पितं ते पदाम्बुजं प्रणुकुचे सुधा क्रन्तिरचयं मधुरया गिरा बल्गुवाक्यया उदमनो गया पुष्करे क्षण विधि करे वीर मुयति रधर सिधुना प्याय सुना तव तथामृतं तप्त जीवनं कविभिरीडितं कल्मषापः श्रवण मंगलं श्रीमदाततं भुवि गृणनुदिते भूरिदा जना प्रसितं प्रिया प्रेम वीक्षणा विहरणं च ध्यान मंगलम् रहसि संविदो यार देशप्रसा कुहकनो मना क्षोभयन्ति तदसि अनवृजा चारयन् पशु नलिन सुन्दरं नाटते पदम् शीलतृणाङ्गुकै शीलतीर्णा कलिलतां मना कान्त गच्छति
विरचति परिचये नीलकुन्तलैर्वनरुहाननं बिभ्रतावतं घनरजस्वलं दर्शयन् मुहुः मनसि नास्मरं वीरयच्छसि कामदं परमयाचितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शान्तमं च ते रमणनास्मरे सर्वयाधियम् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागे स्मारणं प्रणाम पितरवीरनास्तेयरामतं हठदियद्भवानन्दिकाननं त्रुटिर्गायति कामपश्यता कुटिलकुन्तलं श्रीमुखं च ते जडौदीक्षतां भक्ष्मकृतृषां भगिसुतान्मया भ्रातृबान्धवा गतिविलङ्घते तच्युता गता गतिविदास्तमो गीतमोहिता कितवयोषिता कस्तजेन्दृशै रहसि संविदं रक्षयोदयं प्रहसिताननं प्रेम वीक्षणं बृहदुरासियो वीक्षामते मूलते स्पृहा मुह्यते मना ब्रजवनौकसां व्यक्तिरङ्गते व्रजनहर्जलं विश्वमङ्गलं त्यजमार्जना वस्त्रहात्मना स्वजनरतुषां यत्ते सुराचरणां गुरुहं तनेषु भीतासनैर्यदधि मयि कर्कशेषु तेनाट्यभीमटसित व्यथते न किंसे कूर्पादिभिर्विभतिधि भवदायशानः। ओम शुद्ध श्री भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नाम एकविंशः श्री राधा कृष्णार्पणमस्तु। सुस्वरं राजन कृष्ण दर्शन लालसा तासामाज भूषोरीश्वरमान्मुखाम्बुजा पीताम्बरधरा सत्वी साक्षात् मन्मथ मन्मथा तम्बलोक्यागतं प्रेष्ठां प्रीत्युत्फुल्लतशोभला उत्तरस्तरणीमुपस्सर्वाः तन्महाप्राणिविभागतं काचकराम्बुजं शौरेर्जनिर्हेतनिनामुदा काचिदधारतद्बाहुं हंसे चन्दनभूषितं काचिदञ्जनिना गृह्णात्तन्मेताम्बूलचर्पितम् एकातङ्घ्रिकमलं संस्तप्तातनयोरुधा एका भूमिमा बन्धो प्रेमसन्नन्दतुहला घनति वैक्षक्षाक्षेपैः सन्दष्टदशसञ्चला अपरानिषद्भ्यानुसानातमुखाम्बुजम् आभीतमपि नातप्यसन्तस्तश्चरणं यथा तं काचन्द्रेन्द्ररन्ध्रेणोरुदिकृत्यनिर्यच पुलकाङ्गुर्याति योगीवानन्दसंस्मृता सर्वार्थाः केशवालोको परमोत्सव निर्भृता जौर्विरजं तापं प्राज्ञं प्राप्य धातुनः ताभिर्विदुषुकाभिर्भगवान् च दोबुधः गुरोत्तादिकं तातो पुरुषा सन्धिभिर्यथा ताः समादाय दालिन्द्या निर्विश्य भुविनं विभुः विकसत्कुन्दमन्दारो सुरभ्यनिलषट्पदं शरच्चन्द्रां सुसन्दोहोध्वस्तदोषात्मा शिवं कृष्णायाः हस्ततल्लातिकोमलबालः तद्दर्शनालादिदूतरद्रुजो मनोरथान्तं सुषयो यथा स्वैरोत्तरीयैः कुचकुङ्कुमाङ्कितैः रचीकृपन्नासनमामबन्धवे तत्रोपविष्टो भगवान् स ईश्वरो
योगेश्वरान्तर्निकल्पितासना चकास गोपी परिषद्गतोर्जिता त्रैलोक्यलक्ष्मेकपदं वपुर्दद सवाजयित्वा तमनङ्गदीपनं साहसलीलेक्षणवे ब्रह्मभुवा संस्पर्शनेनाङ्ककृताङ्गिहस्तयो संस्तोकैषा कुपिता बभासिनी गोप्य ऊचो भजतोरु भजन्ते को एक एतद्विपर्यय नोभयांश्च भजन्ते को एतन्नो भूरि साधुको श्री भगवान् वाच मिथो भजन्ते सख्यः स्वात्मिकान्तोद्यमाहिते न तत्र सर्वदं स्वार्थं तद्विनान्यथा भजन्त भजतो एवैकन्नाः पितरो यथा धर्मो नृपवादोत्रो सौहृदं च सुमध्यमा भजतोऽपि न वै केचित् भजन्त भजतः कुतः आत्मा रामायात्मकामा आगतज्ञा गुरुद्रा नाहं तु सख्यो भजतोऽपि जन्तु भजाम्यमीषामनुवृत्तिवृत्ते यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यं निवृतो न वेदो एवं मदर्थो च्युतिलोकवेद स्वानां हि वो मय्यनुवृत्ते मला मया परोक्षं महतातिरोहितं मासूयुतं मार्हतप्रिया न पारेहं निरवत्य संयुधा सुसाधुकृत्यं निबुधायुषाभिधा यामा भजन्तो जगे संस्कृता संप्रेक्षितत्वः प्रतियातु साधुना। ओम सत्य श्रीमद् भागवते महापुराणे पार्वत्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपी सान्त्वनं नाम वात्रंसः श्री रासबिहारी चरणार्पणमस्तु। तत्रारभत गोविन्दो रासक्रीडामनुव्रते श्रीरत्नैरन्वितः प्रीतैरन्योन्याबद्धबाहुः रासोत्सवः सम्पन्नो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन दासामद्वैतयोर्दयो प्रविष्टेन गीतानां कण्ठे स्वर्णकटं प्रिया यं वन्दे रन्नवस्तावदमानससङ्कुलं दिवोपसां सदाराणामोऽस्याफलतात्मना ततो दुन्दुभयो नेदोर्निपेतोपसमृष्टयः जगुर्गन्धर्वपत्न्यः सत्रीकासत्यशोभनं वलयानां पुराणां किङ्किणीनां दयोशिवां सप्रियाणां भूतशब्दात्मलो रासमण्डले तत्रादिषु सुमेधाभिर्भगवान् वेङ्कटेश्वरः मध्ये मणीनां हेमानां महामनोज्ञः पादन्यासैः भुजविधुदिभिः सस्मिता भूविलासैः भजन् मध्ये चलभुजपटैः कुण्डलैर्मण्डलोलैः स्वैद्यन्मुख्यः कमलर्सना ग्रन्थयः कृष्णमध्वो गायन्त्यस्तं तडिदेवता मेघचक्रे विरेजुः उच्चैर्गुरुनित्यमाना ऋतुकण्ठोरुतिप्रिया कृष्णाभिमलसमुदिता यतीतेन नमामः काष्ठसमं मुकुन्देनो सुरजातिर्मिश्रिता उन्नन्ये पूजिता तेन प्रियता साधु साध्विति तदेव ध्रुवमुन्नन्ये तस्यै मानं च भवत् काचिद्रास्परिश्रान्ता पार्श्वस्थसगदावृता तग्राहबाहुना स्कन्दं फलद्वलयमल्लिका तत्रेकाविकटं बाहुं कृष्णस्योत्पलसौभगं चन्द्रालितमाग्राय ईश्वरोमाचुशुम्भः कस्याचिन्नाट्यक्षिप्तो कुमलत्वसमन्वितं गण्डं गण्डे सङ्गसत्यादातां मूलचर्चितं नित्यं देवा इति काचित् पूजन्यूपरमेखला पार्श्वस्थाच्युतहस्ताब्जं श्रान्तादात्तनयोः गोप्यो लब्धाच्युतं कान्तं श्रीकान्तवल्लभं वेदितकण्ठस्तोर्भ्यां कायन्तस्थं कर्णोत्पलालकपिटङ्ककपोलकर्णो भद्रश्रियो वलयनो पुरघोषवादी गोप्याः समं भगवता ननतो स्वकेशं सहस्रजो भ्रमरगायकरासगोचरा एवं परिष्वङ्गकरा विमर्श नेत्ये क्षणोग्राः
देवे रमेशो ब्रज सुंदरी यथार्वकास्वा प्रतिबिंब बेरमा तरंग संगा पदाकुलेया केशांतुलम कुचपट्टिका नाजा प्रतियो गुणनम वजस्त्रियो विश्वस्तमाल्या भरणा कुरुद्वा कृष्ण विक्रीडितं वीक्ष्य मुहुः केचरस्त्रियः कामान्विताः सहान्तश्चो सर्वो विस्मितो भवन् कृत्वा तावन्तमात्मानं यावती रूपयोषितः एवे च भगवान् काभिरात्मा रामोऽपि लीलया तासामतिविधानेन स्वान्तानां वदनानि सह रामजित्कर्णः प्रेम्णा सुन्दरेणाङ्गपाणिनो ऊट्याः स्फुरत्पुरकुण्डलकुन्तलद्वे गण्डालस्या सुजितहासनिरीक्षणेनो मानं दधतिर्षभा स जगुः कृतानि पुण्यानि ताररुहा स्परशा प्रमोदा ताभेताः सममपोहितुमङ्गसङ्गा दृष्टा सदा सकुचकुङ्कुमरञ्जिताया गन्धर्वपालिविरनो हृदया विशर्वा शान्तो गदीभिर्भराड्भिर्भिन्नसेतु सौम्यास्यनं युवतिभिः परिषेचमाना प्रेम्रेक्षिता प्रहसति भिरितस्ततुङ्गो वैमानिकैः कुसुमपर्शविरीयमानो प्रेमे स्वयं स्वरतिरा कृगजेन्द्रलीला तथा च कृष्णो पवने चलातला प्रसूनगन्धायनजो ददाकरेणुमि एवं शशाङ्काश्चुरिरादिता निशा ससद्यकामोरता बलाना शिशेवयात्मन्यवरोधसौरिता सर्वासरताव्यकथा रसास्याः राजोवाच संस्थापनाय धर्मस्य प्रशमाय तरस्य च अवतीर्णो हि भगवान् कंसेन जगदीश्वरः सकथं धर्मसेतूनां भक्ता कर्ता विरक्षिता प्रदीपमाचरत् ब्रह्मन् परदाराभिदर्शनम् आप्तकामो यदुपतिः कृतवान् वै जुगुप्सितः किमभिप्राये तन्नः संशयं चिन्तिषु श्रीशुकवाच धर्मव्यतिक्रमो दृष्ट्वा ईश्वराणां च साहसम् एतेषां न दोषाय बन्धे सर्वभुजो यथा नैव समाचरे जातु मनसापि अनीश्वरः विनश्यत्याचरन् मौढ्यात् यथा रुद्रोक्तिजं ईश्वराणां पथः सत्यं तथैवाचरितं भजेत् तेषां स्वभजो युक्तं मुक्तिमां तत्समाचरे कुशलाचरिते नैषां मे स्वार्थो न विद्यते विपर्ययेवानर्थो निरहङ्कारिणां प्लुः किमुदाकृतत्वानां तेन वर्तिते बहुकसाम् येषु दुश्चेषितव्यानां कुशलाकुशलान्वयः यत्पादपङ्कजपरागनिषेधृत्वा योगप्रभावविदिताखिलकर्मबन्धा स्वैलं चरन्ति मुनयोऽपि न नय्यमानाः तस्यैच्छयात्मपुरुषः कुतेव बन्धः गोपीनां तत्पदीनां च सर्वेषामेव देहिनां यो तच्चरति सोऽध्यक्षाकीटनेनेयतेवा अनुग्रहाय भूतानां मानुषं देवास्तिवा भजते तादृशी लीलायाः सुवातरो भवे नासूयं खलु कृष्णाय मोहिता तत्समायया मन्यमाना सुपार्श्वस्थान् स्वान्तान् दानान् विदुदसा तन्पराकृपावत्ते वासुदेवानुमोदिता अनिच्छन्तो ये बुद्ध्या स्वतः भगवतः विक्रीडितं ब्रजवधूर्विदितं च कृष्णो श्रद्धान्वितो शुश्रूषया तथ वर्णयेया भक्तिं
प्रथिलाभकामं रद्रोगमास्वपहिनोत्यचिरेण दीर्घं विक्रीडितं व्रजवधूभिर्नं च कृष्णो सदान्वितो शृणुयादतपर्णयेद्या भक्तिं परां भगवती प्रतिलाभकामं रद्रोगमास्वपहिनोत्यचिरेण दीर्घम्। ओम स्तुत्य श्रीमद्भागवते महापुराणे हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे राम राम हरे हरे। राधे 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 जय श्री राधे। श्री राधे जय थोड़ा श्री राधे। ओम रत्नेश्वर्यै नमः ज्वालामालिन्यै नमः सर्वोपचारार्थे गन्धाक्षरपुष्पाणि समर्पयामि। हरिः ओम चन्द्रमा मनसो जातचक्षुः सूर्यो वजायत श्रोत्राद्वारिश्च प्राणस्य मुखादग्निरजायतः। श्रीबाके बिहारी तेरी आरती के बिहारी तेरी आरती गा